ॐ यजुर्वेदाय स्वाहा। ॐ सामवेदाय स्वाहा। हरि ओम अथर्ववेदाय स्वाहा। ॐ कीर्ति स्वाहा। हरि ओम लक्ष्मी स्वाहा। ॐ धृति स्वाहा। ॐ मेधायै स्वाहा। ॐ प्रज्ञायै स्वाहा। ॐ सरस्वत्यै नमः स्वाहा। ॐ नवदुर्गायै स्वाहा। ॐ वेदमाता गायत्री देव्यै नमः स्वाहा। ॐ चण्डिकायै नमः स्वाहा। ॐ शारदायै स्वाहा। ॐ इन्द्राय नमः स्वाहा। ॐ कुबेराय नमः स्वाहा। धन्वन्तराय स्वाहा। ॐ त्र्यम्बकाय स्वाहा। नीलकण्ठाय स्वाहा। ॐ वृषभध्वजाय स्वाहा। ॐ पशुपतये नमः स्वाहा। ॐ भैरवाय स्वाहा। काशी विश्वनाथाय स्वाहा। आठवां जे हाँ, बुझाया ना। ॐ यथा बाणप्रहाराणां कवचं मार्गं भवेत् तद्दिवोपघातानां शान्तिर्भवद्राज्ञदेवता शान्तिमङ्गलमस्तु। हाँ, अब।